गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुदेवो महेश्वरः गुरु परब्रह्म तस्मै श्रीगुरवे नमः अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः तस्मै श्रीगुरवे नमः संसारस्थैः ಭಗವತ್ ಸಾಕ್ಷಕಾರ ಪ್ರಾಪ್ತಿ ಪ್ರತಿವೇಶಿ ಮಹಾಶಯ ಸಂಸಾರಸ್ಥಃ ಭಗವತ್ ಸಾಕ್ಷಾತ್ಕಾರು ಶಕ್ ನಿಶ್ಚಯ ಶಕ್ನೋತಿ ಇಂತೂ ತದರ್ಥ ಸೂಚಿತವತ್ನ ಸರ್ವ ಸಾಧುಸಂಗೀಯ ಪ್ರಾಥನಾ ಕಣೀಯ भगवतः कृते रोदितव्यं सूची श्लिष्टमृत् इव कामक्रोधलोभपापबुद्धयः सूची प्रमार्जते चेत् तस्यै श्लिष्टा मृत् अपगच्छति तदा झटिति अयस्कान्तः सूचीं समाकर्षति तथा एव शुद्धं मनः देवेन समाकृष्टं भवति तदा तत् मनः भगवतः दर्शनं प्राप्नोति भगवत् साक्षात्कारार्थं चित्तशुद्धिः भवेत् संसारस्थेन भगवतः साक्षात्कारं प्राप्तुं किमर्थं न शक्यते तदर्थं मया सूचितवत् ಸಾಧುಸಂಗೀಯ ಭಗವದರ್ಥ ವ್ಯಾಕುಲತೆಯ ರೋದನೀಯ ನಿರ್ಜನ ಪ್ರದೇಶ ವಾಸ ಕಣೀಯ ಮುಕ್ತಿಂ ಪ್ರಾಪ್ತ ಗುರುಪದೇಶ ಪಾಲಶಿ ತರ್ಹಿ ಸಂಸಾರಿ ಅದ ಮುಕ್ತಿಂ ಪ್ರೀರಕೃಷ್ಣ ಅದ ಮುಕ್ತಿಂ ಪ್ರಾಪ್ನು

तानि कार्याणि कृतवन्तः नर्तकी शिरसि घटान् निधाय नृत्यति किल तथा पश्चिमभारतस्य महिलाः जलघटं मस्तके ऊढ्वा वदन्त्यः हसन्त्यः चलन्ति यत् तत् न दृष्टवान् वा त्वं गुरुप्राप्तिमार्गः प्रतिवेशी गुरूपदेशस्य विषये भवान् इदानीम् उक्तवान् खलु अस्माभिः गुरुः कथं प्राप्तव्यः श्रीरामकृष्णः सर्वे गुरुः भवितुं न शक्नुवन्ति केवलम् अवतारपुरुषः एव गुरुः भवितुं शक्नोति देवः एव युगे युगे गुरुरूपेण अवतरति